पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः स गङ्गा सगया सेतुः सकाशी स च पुष्करम् गिह्वाग्रे वर्तते यस्या वारणास्यां कुरुक्षेत्रे नैमिषारण्य एव च सत्कृतं तेन येनोक्तम् अरित्यक्षरद्वयम् पृथिव्यां यानि तीर्थानि पुण्यन्यायतनानि च प्राप्तानि तानि येनोक्तम् हरिचक्षरद्वयं गवां कोटिसहस्राणि हेमकन्या च चा। दत्तं चात्तेन येनोक्तौ हरिचक्षरद्वयौ ऋग्वेदोधयजुर्वेदः सामवेदोऽप्यधर्मणः अधीतस्तेन येनोक्तं हरित्यक्षरद्वयम् अश्वमेधैर्महायज्ञैः वाजपेयशतैरपि इष्टं स्यात्तेन येनोक्तं हरित्यक्षरद्वयं बद्धपरिकरस्तेन मोक्षाय गमनं प्रति सकृदुच्चारितं येन हरित्यक्षरद्वयौ हर्यष्टकमिदं पुण्यं प्रातरुद्धाय पठेत् आयुष्यं बलमारोग्यं यशो वृद्धिश्रियावहौ प्रह्लादेन कृतौ स्तोत्रं दुःखसागरशोषणं यः पठेत् स नरो याति तद्विष्णो परमौ पदम् इति श्रीहरि अष्टकं सम्पूर्णम् हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः स गङ्गा सगया सेतुः सकाशी स च पुष्करम् वर्तते यस्या हरिचक्षरद्वयो वारणास्यां कुरुक्षेत्रे नैमिषारण्य एव च सत्कृतं तेन येनोक्तं हरिचरद्वयं पृथिव्यां यानि तीर्थानि पुण्यन्यायतनानि च प्राप्तानि तानि येनोक्तम् हरिचक्षरद्वयं गवां कोटिसहस्राणि हेमकन्याशतानि च चा। दत्तं चातेन येनोक्तौ हरिचक्षरद्वयम् ऋग्वेदोदयजुर्वेदः काममेधोऽप्यधर्मणः अधीतस्तेन येनोक्तं हरित्यक्षरद्वयम् अश्वमेधैर्महायज्ञैः ये ये वाजपेयशतैरपि इष्टं स्यात्तेन येनोक्तं बद्धपरिकरस्तेन मोक्षाय गमनं प्रती सकृदुच्चारितं येन हरित्यक्षरद्वयौ हर्यष्टकमिदं पुण्यं प्रातरुद्धाय य पठेत् आयुष्यं बलमारोग्यं यशोवृद्धिश्रियावहम् प्रह्लादेन कृतं स्तोत्रं दुःखसागरशोषणं यः पठेत् स नरो याति तद्विष्णो परमौ पदम् इति श्रीहरि सम्पूर्णम् निर्गरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः स गङ्गा सगया सेतुः सकाशी स च पुष्करम् गिह्वाग्रे वर्तते यस्या हरिचक्षरद्वयो वारणास्यां कुरुक्षेत्रे नैमिषारण्य एव च सत्कृतं तेन येनोक्तं हरिच्यक्षरद्वयं पृथिव्यां यानि तीर्थानि पुण्यन्यायतनानि च प्राप्तानि तानि येनोक्तम् हरिचक्षरद्वयं गवां कोटिसहस्राणि हेमकन्या च चा। दत्तं चातेन येनोक्तौ हरिचक्षरद्वयम् साममेधोऽप्यधर्मणः अधीतस्तेन येनोक्तं हरित्यक्षरद्वयम् अश्वमेधैर्महायज्ञैः ये वाजपेयशतैरपि इष्टं स्यात्तेन येनोक्तं हरित्यक्षरद्वयम् परिकरस्तेन मोक्षाय गमनं प्रती सकृदुच्चारितं येन हरित्यक्षरद्वयौ हर्यष्टकमिदं पुण्यं प्रातरुद्धाय य पठेत् आयुष्यं बलमारोग्यं यशो वृद्धिश्रियावहम् प्रह्लादेन कृतं स्तोत्रं दुःखसागरशोषणं यः पठेत् स नरो याति तद्विष्णो परमौ पदम् इति श्रीहरि सम्पूर्णम्